कल्याणवृष्टिभिरिवामृतपूरिताभिः लक्ष्मीस्वयं वरणमङ्गलदीपिकाभिः सेवाभिरम्ब तव पादसरोजमूले नाकारिकिं मनसि भाग्यवताञ्जनानाम् एतावदेवजननिःस्पृहणीयमस्ते त्वद्वन्दनेषु सलिलस्थगिते च नेत्रे धरुणायुतसोदरस्य त्वद्विग्रहस्य परया सुधयाप्लुतस्य त्वनामकनुषाः कति न सन्ति ब्रह्मादयः प्रतिभवं प्रलयाभिभूताः एकस्य एव जननि स्थिरसिद्धिरास्ते यः पादयोस्तव प्रणतिं करोति लब्ध्वा सकृत् त्रिपुरसुन्दरितावकीनं तारुण्यकन्दलितकान्तिभरं कटाक्षं कन्दर्पकोटिसुभगास्त्वयि भक्तिभाजः सम्मोहयन्ति तरुणीर्भुवनत्रयेपि ह्रीङ्कारमेव तव नाम गृणन्ति वेदाः मातस्त्रिकोणनिनये त्रिपुरे त्रिनेत्रे त्वत्संस्मृतो यमभटाभिभवं विहाय दीव्यन्ति नन्दनवने सह लोकपालैः हन्तुः पुरामधिकलम् परिपीयमानः क्रूरः कथं न भविता गरलस्य वेगः नाश्वासनाय यदि मातरिदन्तवार्धं देहस्य शश्वतमृता प्लुतशीतलस्य सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवित्वदङ्घ्रिसरसीरुहयोः प्रणामः किञ्च स्फुरन् मकुटमुज्ज्वलमातपत्रं द्वे चामरे च महतीं वसुधां ददाति ल्पद्रुमैरभिमतप्रतिपादनेषु तारुण्यवारिधिभिरम्बभवत्कटाक्षैः आलोकयत्रिपुरसुन्दरि मामनाथं त्वय्येव भक्तिभरितं त्वयि बद्धतृष्णम् हन्तेतरेष्वपि मनांसि निधाय चान्ये भक्तिं वहन्ति किल पामरदैवतेषु त्वामेव देवि मनसा समनुस्मरामि त्वामेव नौमि शरणं जननि त्वमेव लक्ष्येषु सत्स्वपि कटाक्षनिरीक्षणानाम् आलोकयत्रिपुरसुन्दरि मां कदाचित् नूनं मया तु सदृशः करुणैकपात्रं जातो जनिष्यति जनो न च जायते वा ह्रींह्रीमिति प्रतिदिनं जपतान्तवाख्या किं नामदुर्लभमिह त्रिपुराधिवासे माला किरीटमदवारणमाननीया तान् सेवते वसुमती स्वयमेव लक्ष्मीः सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशङ्कलयन्तु नान्यम् संहृतिषु कल्पितताण्डवस्य देवस्य खण्डपरशोः परभैरवस्य पर पाशाङ्कुशैक्षवशरासनपुष्पबाणा साक्षिणी विजयते तव मूर्तिरेका ग्नं सदा भवतु मातरिदं तवार्धं तेजः परं बहुलकुङ्कुमपङ्कशोणं भास्वत्किरीटममृतां शुकलावतं सं मध्ये त्रिकोणनिलयं परमामृतार्द्रम् ह्रीङ्कारमेव तव नाम तदेवरूपम् त्वन्नाम दुर्लभमिह त्रिपुरे गृणन्ति त्वत्तेजसा परिणतं वियदादिभूतं सौख्यं तनोति सरसीरुहसं ह्रीङ्कार त्रयसम्पुटेन महता मन्त्रेण सन्दीपितं स्तोत्रम् यः प्रतिवासरम् तव पुरो मातर्जपेन्मन्त्रवित् तस्य क्षोणि भुजो भवन्ति वशगा लक्ष्मीश्चिरस्थायिनी भरिता वाणी निर्मलसूक्तिभारभरिता जागर्ति दीर्घं वयः